शनिस्तवराजस्तोत्रं विनियोगः। ॐ अस्य श्री शनैश्चरस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः आपो देवता शनैश्चर प्रीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरश्चेमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्वरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः। रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युताम्। सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांशगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशी। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा। शशी मरुत्कुबेरश्च ईशानः सूर्यात्मभूः। विष्णुर्हरो गणपतिः कुमारः कामईश्वरः। कर्ता हर्ता पालयिता राज्येषु राज्यदायकः। छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः। क्रूरकर्मविधाता च कर्मावरोधकः। तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरर्गतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिदृक्षदयिता त्रयोदशि तिथिप्रियः। तिथात्मा तिथिगणो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः। नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नाम्नां शौरे छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे। दशासु च गते शौरे तदा स्तवमिमं पठेत्। पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः। विधाय लोहप्रतिमां नरो दुःखादिमुच्यते। बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। स्तवं निशम्य पार्थस्य प्रत्यक्षोऽभूत् शनैश्वरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा।
ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरश्चेमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्वरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांशगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णुर्हरो गणपतिः कुमारः कामईश्वरः कर्ता हर्ता पालयिता राज्येषु राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च कर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरर्गतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरे छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनेश्वरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरश्चेमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु
मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्वरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पातुखिलं वपुः रक्षामेतां पठे नित्यं शौरेर्नाम बलैर्युताम् सुखी पुत्री चिरायुश्च भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांशगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णुर्हरो गणपतिः कुमारः कामईश्वरः कर्ता हर्ता पालयिता राज्येषु राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्मविधाता च कर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरर्गतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिदृक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर्नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरे छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरैः विधाय लोहप्रतिमां नरो दुःखादिमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनेश्वरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा।